पाठस्य वाचनं कुर्मः तत्वाचनं संधि सहितं तथा च संधि विग्रहं कृत्वा भविष्यति। आसीत् सुदासो नाम सुदासः नाम कश्चित् उद्यानपालः कश्चित् उद्यानपालः तस्य तडागे कदाचित् सत्यपि सति अपि शिशिरऋतावेकं शिशिरऋतौ एकं पद्मं व्यकसत् व्योम्नीव व्योम्नी इव बालसूर्यबिम्बम्। सोऽचिन्तयत् सः अचिन्तयत् अहो महिमा परमात्मानः यदेतादृशे यत् एतादृशे काले अतिशीते काले अतिशीते विभूषितो मे विभूषितः मे तडाग एतस्य तडागः एतस्य सरसिजस्य विकासेन। एतत् सरसिजं विक्रीय अहम् विक्रियाहम् विपुलं धनं प्राप्नुयाम् इति। एवं संचिन्त्य सः तत् विक्रेतुं राजसद्मनः पुरतः स्थितः। अत्रांतरे तेनैव अध्वना कश्चित् श्रीमान् सार्थवाहः समायातः। सोऽवदत् सः अवदत् भद्र भगवान् सुगतः सम्प्रति एतस्मिन् नगरे वसति। महात्मनः तस्य पूजार्थम् इदं कमलम् अभ्यर्थये। तत् कियता मूल्येन ददासि? उद्यानपालः अब्रवीत् एकेन सुवर्णनाणकेन। अथ सः सार्थवाहः यावत् तत् कमलं क्रेतुम् इच्छति तावदेवापरो धनवान् श्रेष्ठी अपि सुगतदर्शनार्थं गच्छन् तत्र समुपस्थितः। नीरजमूल्यं पृच्छन्तं तं श्रेष्ठिनम् उद्यानपालः अब्रूत एषः महाभागः एकं सुवर्णनाणकम् एतस्य अर्थे दातुम् इच्छति। श्रेष्ठी अगदत् अहम् 10 सुवर्णनाणकानि यच्छामि। सार्थवाहः अभणत् अहम् 100 सुवर्णनाणकानि प्रयच्छामि। तयोः विवादं श्रुत्वा सुदासः व्यमृशत् यस्य कृते एतौ कमलम् एतत् क्रेतुम् इच्छतः नूनं सः सुगतः एव अधिकतमं मूल्यं मह्यं दद्यात् इति। अतः सः उद्यानपालः तौ अभाषत नैतद्भो विक्रेतुमिच्छामि इति। न एतत् भोः विक्रेतुम् इच्छामि इति। एतस्मिन् भागे विद्यमानाः सन्धयः एवं सन्ति। कश्चिदुद्यानपालः प्रथमः शब्दः अस्ति कश्चित्, अनन्तरशब्दः अस्ति उद्यानपालः। कश्चित् इत्यस्य अन्ते यः तकारः अस्ति ततः अग्रे उ इति स्वरः विद्यते, तेन तकारस्य स्थाने दकारः आगच्छति, तेन सन्धिः भवति कश्चिदुद्यानपालः इति। शिशिरऋतावेकम् इत्यत्र प्रथमः शब्दः अस्ति शिशिरऋतौ, अपरः शब्दः अस्ति एकम्।
वस्तुतः शिशिर ऋतौ इत्यत्रपि एकः सन्धिः भवितुम् अर्हति। शिशिर ऋतौ इति सा सन्धिः भवेत्, तथापि अवगमनार्थं सुलभं भवेत् इत्यर्थं सा सन्धिः अत्र न दत्तः अस्ति। शिशिर तथा ऋतौ एतयोः शब्दयोः मध्ये एका सूक्ष्मरेखा दृश्यते। व्योम्नी व इत्यस्य विग्रहः अस्ति व्योम्नी तथा च इव। तत्र उभयत्र इकारः अस्ति, व्योम्नी इत्यस्य अन्ते विद्यमानः ह्रस्वः इकारः, अनन्तरम् इव पदस्य आदौ विद्यमानः ह्रस्वः इकारः। उभयोः मेलनेन इकारः दीर्घः भवति, तेन व्योम्नीव इति सन्धिः दृश्यते। काले अतिशीते एतस्मिन् शब्दे प्रथमः शब्दः अस्ति कालशब्दस्य सप्तमी विभक्तिः काले इति, अनन्तरशब्दः अस्ति अतिशीते। तत्र अतिशीते इत्यस्य शब्दस्य आदौ विद्यमानः अकारः अवग्रहचिह्नेन सन्धौ दर्शितः अस्ति। विक्रियाहम् इत्यत्र प्रथमः शब्दः अस्ति विक्रीय, अनन्तरशब्दः अस्ति अहम् इति। सम्प्रत्येतस्मिन् नगरे इत्यस्मिन् सन्धौ प्रथमः शब्दः अस्ति सम्प्रति, एषः ह्रस्व इकारान्तः अस्ति इति अवधेयम्। अनन्तरशब्दः अस्ति एतस्मिन्, तृतीयः शब्दः अस्ति नगरे इति। तावदेवापरो धनवान् इत्यत्र प्रथमः शब्दः अस्ति तावत्, अनन्तरशब्दः अस्ति एव, अनन्तरम् अपरः, अन्तिमशब्दः अस्ति धनवान्। तावदेवापरो धनवान्। उद्यानपालस्ताव भाषत, प्रथमः शब्दः अस्ति उद्यानपालः, द्वितीयः अस्ति तौ, तृतीयः अस्ति अभाषत। तौ अभाषत इत्यनयोः मध्ये अयादिसन्धिः विद्यते, तेन तौ इत्यस्य अन्ते यः औकारः अस्ति तस्य आव् इति रूपान्तरणं भवति। ताव इति जाते, अनन्तरम् अभाषत इत्यस्य आद्यः अकारः, तस्य मेलनेन ताव भाषत इति सन्धिः भवति। अतः सम्पूर्णः सन्धिः अस्ति उद्यानपालस्ताव भाषत इति। नैतद्भो विक्रेतुमिच्छामि, प्रथमः शब्दः न, अधिकम् एतत्, अनन्तरं भोः, भोः इत्यत्र विसर्गः अस्ति, तस्य लोपः सन्धौ जातः अस्ति। अनन्तरशब्दः अस्ति विक्रेतुं, तथा च अन्तिमशब्दः अस्ति इच्छामि इति। एतस्मिन् पाठ्यांशे ये नूतनाः शब्दाः सन्ति तेषाम् अर्थान् तथा च समग्रस्य पाठ्यांशस्य अर्थं वयम् अग्रिमे भागे पश्यामः। तावत्पर्यन्तं नमो नमः, धन्यवादाः।